श्रीहरिः श्रीविष्णुसहस्रनामस्तोत्रम् शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। ओम ओम श्री परमात्मने नमः। अथ श्री विष्णु सहस्रनाम स्तोत्रम्। ओम विश्वं विष्णुरष्टकारो भूत भव्य भवत्प्रभुः भूतकृद्भूतरुद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी कृतज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहोपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः शर्वः शिवः स्थाणुर्भूतादिर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभोः प्रभुरीश्वरः स्वयंभूः शम्भुरादित्यः पुष्कराक्षो महासुनः अनादिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभो अमरप्रभुः विश्वकर्मा मनुस्त्वष्टा स्थाविष्टः स्थावरो ध्रुवः अग्राह्यः शाश्वतः कृष्णो लोहिताक्षः प्रतर्दनः प्रभूता त्रिकुब्धामा पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्षः कृतघ्नः कुतरात्मवान् सुरेशः शरणं शर्म श्रुताः प्रजाभवः अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः वृषाकपर्मे आत्मा सर्वयोगविनिःसृतः वस्त्रसुमनाः सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो भौशिरा बभुर्विशोनिः शुश्रावः अमृतः शाश्वतः ताणुरारोहो महातपाः सर्वगः सर्वविद्वान् विश्वक्सेनो जनार्दनः वेदो वेदविद्वांगो वेदांगो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहः चतुर्दष्ट्रः चतुर्भुजः बृहज्जिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो जयो जेताश्वयोनिः पुनरसुः उपेन्द्रो वामनः परांशुरमोघः शुचिरोर्जितः अतीन्द्रः संग्रह सर्गोद्धतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देशोपः श्रीमान्मयात्मा महादृधृक् महेश्वासो महीभर्ता श्रीनिवासः सतां गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविन्दाम्पतिः मरीचिर्दमनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः तपाः पद्मनाभः प्रजापतिः अमृत्युः सर्वदृक्सिंहः सन्धाता सन्धिमा स्थिरः अजो दुर्मषणः शास्ता विष्णुतात्मा सुरार्यः गुरुर्गुरोत्तमो धामा सत्यः सत्यपराक्रमः निमिषो निमिषः तृग्वी वाचस्पतिर्दार्धीः अग्रनिर्ब्राह्मणीः श्रीमन्यायो नेता समीरणः सहस्रमूर्ध्वा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृत्तात्मा सौर्तः सम्प्रमर्दनः अहः संवर्तको वही नरलिनो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वधृगुषु भुगुभुः सत्कर्ता सत्कृतः साधुर्जुहुन्नारायणनरः असंख्येयो प्रमेयात्मा विशिष्टः शिष्टकृच्छुचिः सिद्धार्थः सिद्धसंकल्पः सिद्धितः सिद्धिसाधनः ऋषाहि ऋषभो विष्णुषपर्वा ऋषोदरः वर्धनोर्धमानश्च वियुक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो सुदोसुः नैकरूपो बृहद्रूपः शिपिष्टः प्रकाशनः ओजस्तेजोधृतिधरः प्रकाशात्मा प्रतापनः वृद्धः स्पष्टाक्षरो मन्त्रचन्द्रांशुर्भास्कराद्युतिः अमृतांशोद्भवो भानुः शाबिन्दुः सुरेश्वरः औषधं जगतः सेतुः सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नलः
कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः युगादिकृद्विगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजेत् इष्टो शिष्टः शिष्टेष्टः शिखण्डीनहंसो वृषः क्रोधः क्रोधकृत्कार्ता विशोभौर्महीधरः अच्युतः प्रथितः प्राणः प्राणदो वासवानुजः अपां निद्राधिष्ठानमप्रमत्तः प्रतिष्ठितः स्कन्दः स्कन्दधरो धुर्योरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः अशोकस्ताननस्तारः शूरः शौरिर्जनेश्वरः अनुकूलः चितावर्तः पद्मी पद्मिनभेक्षणः पद्मनाभो रविन्दाक्षः पद्मगर्भः शरीरभूत् महार्धरुद्धोर्धात्मा महाक्षो गरुडध्वजः अतुलः शरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवास्तुमृत्युञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरः सह महीधरो महाभागो वेगवान्विताशनः उद्भवः क्षोभणो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो स्थानः संस्थानः स्थानदो ध्रुवः परधीः परमस्पष्टस्तुष्टः पुष्टः शुभेक्षणः रामो विरामो विरजो मार्गो न्ययो नयो नयः वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्रणदः प्रणवः पृतुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वार्धोक्षजः ऋतुः सुदर्शनः कालः परमेष्ठी परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो दक्षिणः विस्तारः स्थावरस्थाणुः प्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णः स्थाविष्टो भूर्धर्मयुपो महामकः नक्षत्रनेमिर्नक्षत्री क्षमः क्षमः समीहनः यज्ञैज्यो महेज्यश्च कतुः सत्रं सतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुहृतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत् मनोहरो जितक्रोधो वीरबाहुर्दारणः स्वापनः स्वावशो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मगुब्धर्मकृद्धर्मी सदसत्क्षरं क्षरम् अविज्ञाता सत्रांशुरुधाता कुतलक्षणः घभस्तिनेमिः तत्त्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभोक्ता कपीन्द्रो भूर्दक्षिणः सोमपोऽमृतपः सोमः पुरुजित्पुरुषोत्तमः विनयो जयः सत्यसन्धो दशार्हिः सात्वतां पतिः जीवो विनेता साक्षी मुकुन्दो मृतविक्रमः अम्भो निधनन्तात्मा महो दधिशोऽन्तकः अजो महार्हिः स्वाभाव्योजितमित्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः महर्षिः कपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपदस्त्रीदशाध्यक्षो महाशृङ्गः कृतान्तक्रोत् महावराहो गोविन्दः सुषेणः कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेदः स्वाङ्गोजितः कृष्णो दृढः सङ्कषणोच्युतः वर्णो वारणो वृक्षः पुष्कराक्षो महामनाः भगवान् भगः नन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः श्रेष्ठुर्गतिसत्तमः सुधन्वकण्डपरशुद्धारणो द्रोणप्रदः दिविस्पृक्सरो दृग्व्यासो वाचस्पत्रयो निजः त्रिसामा सामगः सामा निर्वाणं भेषजं भीषक् सन्न्यासकृच्छमः शान्तो निष्ठा शान्तिः परायणम् शुभाङ्गः शान्तिदः त्रष्टा कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता ऋषभाक्षो ऋषप्रियः अनिवर्ती निवृत्तात्मा संक्षेप्ता क्षेमघृच्युवः श्रीवत्सवक्षाः श्रीवासः श्रीपतिः श्रीमताम्बरः श्रीधः श्रीशः श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमाल्लोकत्रयाश्रयः स्वक्षः स्वङ्गः चितानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिच्छिन्न संशयः उदीर्णः सर्वतचक्षुर्णीशः शाश्वतस्थिरः भूषयो भूषणो भूतृविशोकः शोकनाशनः अर्चिष्मानिर्चितः कुम्भो शुद्धात्मा शोधनः अनिरुद्धो प्रत्यतः प्रद्युम्नो मितविक्रमः
कालनेमिनिः वीरः शौरिः शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिः हरिः कामदेवः कामपालः कामी कान्तः कृतागमः अनिर्देशो पुर्विष्णुर्वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकुद्ब्रह्म ब्रह्म ब्रह्मवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्म महातेज महोर्गः महाक्रतुर्महायज्वा महायज्ञो महाहविः स्तव्यः स्तवप्रियः स्तोत्रं तुतिः स्तोतारणप्रियः पूर्णः पूरयिता पुण्यः पुण्यकीर्तिर्नामयः मनोजवतीर्थकरो सुरेता सुप्रदः वसुप्रदो वासुदेवो वसुसुमना हविः सद्गतिः सत्रुतिः सत्ता सद्भूतिः सत्परायणः शूरसेनो यजुश्रेष्ठः सन्निवासः सुयामनः भूता वासो वासुदेवः सर्वासुनिलयो नलः दर्पः दर्पदो दृप्तो दुर्धरो थापराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिर्मूर्तिमान् अनेकर्मूर्तिर्व्यक्तः शतमूर्तिशताननः एको नैकः सवः कः किम् एतत्पदमन्नुत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तोत्सलः सुवर्णवर्णो हेमांगो वराङ्गचन्दनाङ्गदी वीरः विषमः शून्यो घृतशीरश्चलश्चलः अमानी मानदो मान्यो लोकस्वामी त्रिलोकधृक् सुमेधा मेधजो धन्यः सत्यमेधा धराधरः तेजोरुषो धुतिधरः सर्वक्षत्रभृताम्बुरः प्रग्रहो निग्रहो व्याघ्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्ति चतुर्बाहुः चतुर्व्यूहः चतुर्गतिः चतुरात्मा चतुर्भाव चतुर्वेद विदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुर्तिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरार्यः शुभांगो लोकसारंगः सुतंतु स्तंतु वर्धनः इंद्रकर्म महाकर्म कृतकर्म कृतागमः उद्भवः सुंदरः सुन्दोरत्नाभः सुलोचनः अर्को वजसनः शृंगे जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः महाहृदो महाकर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो निलः अमृताशोऽमृतोपभू सर्वज्ञः सर्वतोमुखः सुलभः सुवृतः सिद्धः शत्रुजिच्छत्रुतापनः न्याग्रोधोदुम्बरो शतचुणुरान्ध्रनिशोदनः सहस्रार्चिः सप्ताजिह्वः सप्तैदः सप्तवाहनः अमूर्तिरणघोचिन्त्यो भयकृद्भयनाशनः अनुबृहत्कृशः स्थूलो गुणर्भिर्गुणो महान् अधृतः स्वधृतः स्वास्यः प्रग्वांशोंशोर्धनः भारमुत्खातीतो योगी योगेशः सर्वकामदः आश्रमः श्रमणः क्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयितादमः अपराजितः सर्वसाहो नियन्ता नियमो यमः सत्त्वात्मात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायः प्रियार्होर्हिः प्रियाकृत्प्रीतिवर्धनः विहासगतिर्ज्योतिः सुरुचिहृद्भुगुवुः रविर्विरोचनः सूर्यः सविता रविलोचनः अनन्तो हुत्भुग्भोक्ता सुखदो नैकजोऽग्रजः अनिर्विण्णः सदामर्षि लोकाधिष्ठानमद्भुतः सनासनाततमः कपिलः कपिरप्ययः स्वस्तिदः स्वस्तिकृस्वस्ति स्वस्तिभुक् स्वस्ति दक्षिणः अरौद्रः कुण्डली चक्रे विक्रम्योर्जितशासनः शब्दातिगः शब्दसहः शिशिरः शर्वरीकरः अक्रूरः पेचुलो दक्षो दक्षिणः क्षमिणाम्बरः विद्वत्तमो वितभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो धुस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपोऽनन्तश्रीजितमन्युर्भयापहः चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्भो लक्ष्मीः सुवीरोरुचनाङ्गदः जननो जनजन्मादिर्भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पहासः प्रजागरः ऊर्ध्वगः सप्तत्थाचारः प्रणदः प्रणवः पणः प्रमाणं प्रणल्यः प्रणभुत्प्रणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्ममृत्युजरातिगः भूर्भुवः स्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिरज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृज्यज्ञकृध्यग्नि यज्ञभुज्यज्ञसाधनः यज्ञान्तकृध्यज्ञभूयमन्नमन्नाद एव च
आत्मयोनिः स्वयं जातो वैखानः सामगायनः देवकी नन्दनः स्रष्टा क्षितिजः पापनाशनः शङ्खाभृन्नन्दकी चक्रे शाङ्गधन्वगदाधरः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः। कृष्णार्पणमस्तु कृष्णार्पणमस्तु कृष्णार्पणमस्तु। कृष्णं वन्दे जगद्गुरुं